लक्ष्मीदेवताभ्यो नमः प्रणामान् समर्पयामि प्रार्थनां समर्पयामि। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षरब्धभगवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्याकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां। मातर्नमामि कमले कमलायताक्षी श्रीविष्णुर्कमलवासिनि विश्वमातः क्षीरोदये कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। श्री गोविंद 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 श्री महाविष्णुराज्ञाय प्रवर्तमानस्य ब्रह्मणः आयुरार्धे श्रीवराहगन्ते वैवस्वतमन्वन्तरे कलियुगे प्रवादे क्रौञ्जिगद्वीपे रमणकवर्षे ऐन्द्रखण्डे मेरो भारतस्य पश्चिमदिग्भागे प्रशान्तसागरे पुष्करक्षेत्रे राकी मिथिल्ली इत्यादि पर्वतोर्मध्यप्रदेशे मिसिसिपी मिस्सोरी इत्यादि 16 जीवनदीनां समीपस्थिता अमेरिका उत्तर अमेरिका देशे तल्सा महानगरे श्री महालक्ष्मी समेता श्री वेंकटेश्वर स्वामिनः देवालयसन्निधौ यजमानस्यमेव च श्रीमतः दयावरगोत्रोद्भवस्य सत्यनारायणानामधेयस्य स्वातीनामधेयस्य चिरञ्जीविनः शशिकानामधेयस्य अस्माकं सह कुटुम्बानां मम अस्माकं सह कुटुम्बानां क्षेम स्थैर्य धैर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं मम चिरञ्जीविनः जन्म नक्षत्रवशात् जन्म लग्नवशात् नाम राशिवशात् ये ग्रहाः अरिष्ट स्थानेषु स्थित शुभ फल व्याप्यर्थं मम अस्माकं सह कुटुम्बानां दृष्टिदोष नरघोष आदित्यादि नवग्रह दोष परिहारार्थं अन्नप्राशनं समयेन श्री महागणाधिपति पूजा आदित्यादि नवग्रह देवता पूजा करिष्ये। ओम गणानां त्वा गणपतिं वामहे कविं कवीनामुपस्तवसमुं ज्येष्ठराजं ब्रह्मणस्पतान् शृण्वन्नोतिभिस्सीदसादनं धेनुर्वागस्मानवसश्रुतयतो अयं मुहूर्तः सुमुहूर्तोऽस्तु। यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गलां तयोः संस्मरणात् पुंसां सर्वतो जयमङ्गलं। लाभस्तेषां जयस्तेषां हृतस्तेषां येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। श्रीमहागणाधिपतये नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नखचित सिंहासनं समर्पयामि। मन्दकटाक्षरब्रह्मेन्द्र गङ्गाधरां त्वां त्रैलोक्याकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां नमामि कमलायताक्षी श्रीविष्णुर्कमलवासिनि विश्वमातः वन्दे मंगलं दिगश्यामलमूर्तये दिंसां गणरूपाय पुण्यश्लोकाय मङ्गलम्। गरुडगमन तव चरणकमलमिह
शयन भव मदन जनक मम जनन मरण भयहारी भुजग शयन भव मदन जनक मम जनन मरण भयहारी जनन मरण भयहारी मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा शङ्खचक्रधर दुष्टदैत्यहर सर्वलोकशरणा शङ्खचक्र ఉన్నటువంటి పవర్ ఏంటంటే కొంతమంది అండి జనరల్గా ఇళ్లలో అంటే బంగారం పళ్ళలో మనం తినలేమనుకుంటాం జనరల్గా వెండి ప్లేట్లో మధ్యలో బంగారం పువ్వు పెట్టి దాంట్లో భోజనం చేస్తారు అది ఆయుష్ని పెంచుతుంది देवा मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा अगणित गुणगण शरण शरण